ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंधारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणम् अष्टम स्कंध पंचम अध्याय। ब्रह्मा निकट को देवगण को गमन एवं भगवान को ब्रह्मांकर स्तुति। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमो कल्पतरुर्गलितं फलं सुखमुखात् अमृतं द्रवसंयुतं पिबत भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। श्रीशुक उवाच राजन् उदितमेतत्ते हरेः कर्मगणासनं गजेन्द्रमोक्षणं पुण्यं रैवतं तन्तरं शृणु। पंचमो रैवतो नाम मनुस्ताम ससोदर बलिविन्ध्यादयस्तस्य सुता अर्जुनपूर्वकाः। बिहुरीन्द्र सुरगणः राजन् भूतरयादय हिरण्यरोमा वेदशीला ऊर्ध्वबाह्वादयो द्विजा। पत्नी विकुण्ठशुभ्रस्य वैकुण्ठैश्वरसप्तमै तयोः शुक्लया यज्ञे वैकुण्ठो भगवान् स्वयं। वैकुण्ठ कल्पितो येन लोक नमस्कृतः रमया प्रार्थ्यमानेन देव्या तत्प्रियकाम्यया। तस्यानुभावः अथितो गुणाश्च परमोदया भौमान् रेणून् स विगमे जो विष्णोर्वर्णयेत् गुणान्। षष्ठश्च चक्षुषः पुत्र चाक्षुषो नाम वै मनु गुरुपुरुषस्तुभिन्नो प्रमुखाश्चात्मजा। इन्द्रो मन्त्रद्रुमस्तत्र देवाप्यादयो गणः मुनय तत्र वैराजन् अभिस्मद्भिरकादयः। तत्रापि देवसम्भूत्यां वैराज्यासाभवत्सुतः
अजितो नाम भगवान् अंशेन जगतः पतिः पयोधिं येन निर्मत्य सुराणां साधिता सुधा भ्रममाणं वसेद्रुत कूर्मरूपेण मन्दरः राजोवाच तथा भगवता ब्रह्मन् वसितः क्षीरसागरः जदर्थं वा जदस्तञ्जे दधाराम्बूरचात्मनां यथामृतं सुरैः प्राप्तं पञ्चान्यत् अभवत् ततः एतत् भगवतः कर्म वदस्य परमाद्भुतम् त्वया सङ्कथ्यमानेन महिम्ना सात्वतां पतेः नातीत्युप्यति मे चित्तं सुचिरं तापतापितम् सुत उवाच सम्पृष्टो भगवानेवं द्वैपायन सुतो द्विजा अभिनन्द्य हरिर्बीर्यम् अभ्यातष्टुं पृथक्क्रमे श्रीशुक उवाच ददा दुग्धसुरैर्देव बाध्यमाना सीतायुधै गतासे सबो निपतिता नुत्तिष्ठेरन्भूयस यदा दुर्वाससः साक्षात् सिंहालोकास्त्रयो नृप निष्क्रीकास्तां भवं तत्र निषुजित्यादयः क्रियाः नैषामैत्यत्सुरगणा महेन्द्र वरुणादय नाद्यगच्छन् स्वयं मन्त्रयन्तु विनिश्चयम् ततो ब्रह्मसभां जग्मुर्मेरुमूर्धनि सर्वशः सर्वं विज्ञापयां चक्रुः प्रणता परमेष्टिने स विलोक्यं देवाद्वायन् निशित्वात्मान् विगतप्रभान् लोकानां मङ्गलप्रायान् सुरान् यथा विभुः समाहितेन मनसा संस्मरन् पुरुषं परम् उवाचोत्फुल्लवदनो देवान् स भगवान् परम् अहं भवो जयो मथो शिवरादयो मनुष्यतिर्जग्रमघर्मजातयो यस्यावतारां सकला विसर्जिता व्रजाम सर्वे शरणं तमव्ययम् न दस्य बद्धो न च रक्षणीयो नोपेक्षणीया धरणीयपक्षः अथापि सर्गस्थितिसंयमार्थं धत्ते रजः सत्त्वतमांसे काले अयं च तस्य स्थितिपालनक्षणः सप्तं दृष्टानस्य भवाय देहिनां तस्मात् प्रजाम शरणं जगद्गुरुं स्वानां सनोधास्यति संसुरभ्यः श्रीशुक उवाच इत्याभास्य सुरान् वेदः सह देवैररिन्दमम् अधीतस्य पदं साक्षात् जगाम तमसः परम् तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वैवभ्यो श्रुतिमकृतदैवीभिर्गर्भश्रीवहितेन्द्रियः ब्रह्मोवाच अविक्रियं सत्यं अनन्तमाद्यं गुहाशयं निष्कळमप्रत्यकर्म मनो न ग्रयान् वतसा निरुक्तं नमामहे देववरं वरेण्यं विपश्चितं प्राणमनोध्यात्मनाम् अर्चेन्द्रियाभासं समुद्रमग्रणं छायातपौ यत्र नक्षत्रपक्षौ तमक्षरं खं त्रियुगं प्रयामहे अजस्य चक्रं तुजयेर्यमाणं मनोमयं पञ्चदशारभासे त्रीणाभिविद्युत्तलमस्तनेमि जदक्षमाहुस्तमृतं प्रपद्ये ज एकवर्णं तमसः परं तदलोकमव्यक्तमनन्तपारम् आशाञ्चकारोपसुपर्णमेन उपासते जुगरतेन धीरा न यस्य पश्चातिति तर्तिमायां जया जनो मुह्यति वेदनार्थं तं निर्जितात्मात्मगुणं परेशं नमाम भूतेषु समं तरन्तम् इमे बह्यं जप्रियैव तद्वा सत्त्वेन सृष्टा बहिरन्तराभिः गतिं न सूक्ष्मामृषयश्च विद्महे कुतो सुराज्या इतरप्रधानः पादो महीयं स्वकृतैवदस्य चतुर्विधो तत्र हि भूतसर्गः स वै महापुरुषात्मतन्त्रः प्रसीदतां ब्रह्म महाविभूतिः
अम्बस्तु जत्प्रेतोदारबीजं सिद्ध्यन्ति जीवन्त्युलभवर्धमान लोकस्त्रयो यथा किल लोकपाल प्रसीदतां ब्रह्म महाविभूतिः सोमं मनोजस्य समामनन्ति दिवोपसाम्भै बलवद्वायु ईशो नगानां प्रतनः प्रजानां प्रसीदतां नः समहाविभूतिः अग्निर्मुखं यस्य तु जातवेदा जातः क्रियाकाण्डनिमित्तजन्म अन्तः समुद्रेण पतन् सदा सदातुं प्रसीदतां नः समहाविभूतिः यच्चक्षुरासीत् तरुणैर्देवजानं त्रयीमयो ब्रह्मणो एष धिष्ण्यं द्वारं च मुक्तेरमृतं च मृत्यु प्रसीदतां नः समहाविभूतिः यच्चक्षुरासीत् तरुणैर्देवजानं त्रयीमयो ब्रह्मणो एष धिष्ण्यं द्वारं च मुक्ते अमृतं च मृत्युः प्रसीदतां नः समहाविभूतिः प्राणात् रुद्रस्य चराचराणां प्राणः सह बलम्बोजश्च वायुः अन्वास्तु सम्राजमेवानुवाजयन् प्रसीदतां नः समहाविभूतिः श्रोत्राब्दिशो यस्य हृदश्च खानि प्रजग्गिरेखं पुरुषस्य नाभ्यां प्राणेन्द्रियात्मासु शरीरचेतं प्रसीदतां नः समहाविभूतिः बलान् महेन्द्र स्त्रिरसा प्रसादान् मन्युर्गिरीश धिषणान् ग्रन्थि केभ्यश्च छन्दां सुषयो मीढत्रकः प्रसीदतां नः समहाविभूतिः श्रीर्वक्षसपीतश्चयात्मा स्वधर्मः स्तनादितरः पृष्ठतो भूत् दौर्जस्य शिल्लोत्रसरोसविहारात् प्रसीदतां नः समहाविभूतिः विप्रो मुखं ब्रह्म च यस्य गुह्यं राजन्य आसीत् भुजयोर्बलं च पूर्वो विडो जोगुंप्र गिरेद्वेदशूद्रो प्रसीदतां नः समहाविभूतिः लोहोदरात् स्मृतिरुपतर्यो उपर्जहोद्युतिर्नस्तः पशव्य स्पर्शेन कामः भ्रूवोर्जमः पक्वमभवस्तु काल प्रसीदतां नः समहाविभूतिः द्रव्यं वयः कर्मगुणान् विशेषं यज्जोगमाया विहितान् वदन्ति यद्दुर्विभावं प्रबुधा प्रपवादं प्रसीदतां नः समहाविभूतिः नमोऽस्तु तस्मै उपशान्तशक्तये स्वराज्यलाभो प्रतिपूरितात्मने गुणेषु माया रचितेषु वृत्तिभिः न सज्जमानाय नभस्त्रदूतये सत्त्वं नु दर्शयात्मानम् अस्मत्कर्णगोचरं प्रपन्नानां जिद्रसुख्योणां सस्मितं ते मुखाम्बुजम् तैस्तैः स्वेच्छाधृतैः रूपैः काले काले स्वयं विभो कर्म दुर्विषहं जन्नो भगवान् तत्करोति क्लेशभुर्जल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्थानां न तथैवार्पितं त्वयि नावमः कर्मकल्पोऽपि विफलायेश्वरार्पितः कल्पते पुरुषस्यैष सहात्मा द्वैतो हितः यथा हि स्कन्धशाखानां तरोर्मूलवसैतनम् एवम् आराधनं विष्णु सर्वेषामात्मनश्च हि नमस्तुभ्यं अनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गुणेशाय सत्त्वस्थाय च सम्प्रतम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने पञ्चमोऽध्यायः भीमस्यापि रणे भङ्गो मुने अपि मतिभ्रमं यदि शुद्धं वशुद्धं वा मम दोषः न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।